ओम नमो भगवते वासुदेवाय। एकादश स्कंधः अथ द्वाविंशोऽध्यायः। उद्धव उवाच, कति तत्त्वानि विश्वेश संख्यातान्ऋषिभिः प्रभो न वैकादश पञ्चत्रेण याथ त्वमिह शुश्रुम। केचित् षड्विंशतिं प्राहु रपरे पञ्चविंशतिं सप्तैके नव षट् केचित् चत्वार्येकादशापरे केचित् सप्तदश प्राहु षोडशैके त्रयोदश। एतावत् त्वं हि संख्याना मृषयो यद्विवक्षया गायन्ति पृथगायुष्मन् निदं नो वक्तुमर्हसि। श्रीभगवानुवाच, युक्तं च सन्ति सर्वत्र भासन्ते ब्राह्मणा यथा मायां मदीयामुद्गृह्य वदतां किं नु दुर्घटम्। नैतदेवं यथार्थत्वं यदहं वच्मि तत्तथा एवं विवदतां हेतुं शक्तयो मे दुरत्ययाः। यासां व्यतिकरादासीत् विकल्पो वदतां पदं प्राप्ते समदमेप्येति वादस्तमनुसाम्यति। परस्परानुप्रवेशात् तत्त्वानां पुरुषर्षभ पौर्वापर्यप्रसंख्यानं यथा वक्तुर्विवक्षितम्। एकस्मिन्नपि दृश्यन्ते प्रविष्टानीतराणि च पूर्वस्मिन् वा परस्मिन् वा तत्त्वे तत्त्वानि सर्वशः। पौर्वापर्यमतो मीसां प्रसंख्यानमभीप्सतां यथा विविक्तं यद्वक्त्रं गृहिणीमो युक्तिसंभवात् अनाद्यविद्यायुक्तस्य पुरुषस्यात्मवेदनं स्वतो न संभवादन्यस्तत्त्वज्ञो ज्ञानदो भवेत्। पुरुषेश्वरयोरत्र न वैलक्षण्यमणवपि तदन्यकल्पना पार्था ज्ञानं च प्रकृतिर्गुणः। प्रकृतिर्गुणसाम्यं वै प्रकृतिर्नात्मनो गुणाः। सत्त्वं रजस्तम इति स्थित्युत्पत्त्यन्तहेतवः। सत्त्वं ज्ञानं रजः कर्म तमो ज्ञानमिहोच्यते। गुणव्यतिकरः कालः स्वभावः सूत्रमेव च। पुरुषः प्रकृतिर्व्यक्त महंकारो नभो नीलः। ज्योतिरापः क्षितिरिति तत्त्वान्युक्तानि मे नव। श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयः। वाक्पाण्युपस्थपायवघ्रि कर्माण्यङ्गोभयं मनः। शब्दः स्पर्शो रसो गन्धो रूपं चेत्यर्थजातयः। गत्युक्त्युत्सर्गशिल्पानि कर्मायतनसिद्धयः। सर्गादौ प्रकृतिर्ह्यस्य कार्यकारणरूपिणी सत्त्वादिभिर्गुणैर्धत्ते पुरुषो व्यक्त ईक्षते। व्यक्तादयो विकुर्वाणा धातवः पुरुषेक्षया लब्धवीर्याः सृजन्त्यण्डं संघताः प्रकृतेर्बलात्। सप्तैव धातव इति तत्रार्थाः पञ्चखादयः। ज्ञानमात्मोभयाधारस्ततो देहेन्द्रियाशवः। षडित्यत्रापि भूतानि पञ्चषष्ठः परः पुमान् तैर्युक्त आत्मसम्भूतैः सृष्ट्वेदं समुपाविशत्। चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः। जातानि तैरिदं जातं जन्मावयविनः खलु। संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पञ्च पञ्चैकमनसा आत्मा सप्तदशः स्मृतः। तदवत् षोडशसंख्याने आत्मैव मन उच्यते।
भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश एकादशत्वात्मासौ महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषश्च न वेत्यथ इति नाना प्रसंख्यानं तत्वानां ऋषिभिः कृतं सर्वं न्यायं युक्तिमत्वात् विदुषां किमशोभनम् उद्धव उवाच प्रकृतिः पुरुषश्चोभौ यद्यप्यात्मविलक्षणौ अन्योन्यापाश्रयात् कृष्णं दृश्यते न भिदातयोः प्रकृतौ लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मानि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि क्षेत्तुमर्हस्य सर्वज्ञ वचोभिर्नयनैपुणैः त्वत्तो ज्ञानं हि जीवानां प्रमोशस्तेऽत्र शक्तितः त्वमेव ह्यात्ममायाया गतिं वेत्थ न चापरः श्रीभगवानुवाच प्रकृतिः पुरुषश्चेति विकल्पः पुरुषर्षभ एष वैकारिकः सर्गो गुणव्यतिकरात्मकः ममाङ्गमाया गुणमयी अनेकधा विकल्पबुद्धिश्च गुणैर्विधत्ते वैकारिकस्त्रिविधोऽध्यात्ममेक मथाधिदैवमधिभूतमन्यत् दृग्रूपमार्कं वपुरात्र रन्ध्रे परस्परं सिध्यति यः स्वतः खे आत्मा यदेशामपरो य आद्यः स्वयानुभूत्याखिलसिद्धसिद्धिः एवं त्वगादिश्रवणादिचक्षुर्जिह्वादिनाशादि च चित्तयुक्तम् योऽसौ गुणक्षोभकृतो विकारः प्रधानमूलान्महतः प्रसूतः अहं त्रिवृन्मोहविकल्पहेतुर्वैकारिकस्तामस ऐन्द्रियश्च आत्मा परिज्ञानमयो विवादो ह्यस्तीति नास्तीति भिदार्थनिष्ठः व्यर्थोऽपि नैवो परमेत पुंसां मत्तः परावृतधियां स्वलोकात् उद्धव उवाच त्वत्तः परावृतधियः स्वकृतैः कर्मभिः प्रभो उच्चावचान् यथा देहान् गृह्णन्ति विसृजन्ति च तन्ममाख्याहि गोविन्द दुर्विभाव्यमनात्मभिः न हि तत्प्रायशो लोके विद्वांसः सन्ति वञ्चिताः श्रीभगवानुवाच मनः कर्ममयं नृणामिन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन् मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति विषयाभिनिवेशेन नात्मानं यत् स्मरेत् पुनः जन्तोर्वै कस्यचिद्धेतुर्मृत्युरत्यन्तविस्मृतिः जन्मत्वात्मतया पुंसः सर्वभावेन भूरिद विषयस्वीकृतिं प्राहुर्यथा स्वप्नमनोरथः स्वप्नं मनोरथं चेत्थं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमिवात्मानमपूर्वं चानुपश्यति
इंद्रियायन सृष्ट्येदं त्रैविध्यं भाति वस्तुनि बहिरंतर्भिदा हेतुर्जनो सज्जन कृद यथा नित्यदा ह्यंग भूतानि भवन्ति न भवन्ति च कालेन लक्ष्य वेगेन सूक्ष्मत्वात् तन्न दृश्यते यथार्चिसां श्रोतसां च फलानां वा वनस्पतेः तथैव सर्वभूतानां वयोवस्थादयः कृताः सोऽयं दीपोर्चिसां यद्वत् श्रोतसां तदिदं जलं सोऽयं पुमानिति नृणां मृषागीर्धिर्मृषायुषां मा स्वस्य कर्म बीजेन जायते सोऽप्ययं पुमान् म्रियते वामरो भ्रान्त्या यथाग्निर्दारुसंयुतः निषेकगर्भजन्मानि बाल्यकौमारयौवनं वयोमध्यं जरा मृत्यु रित्यवस्थास्तनुर्नव एता मनोरथमयीर्ह्यन्यस्योच्चावचास्तनूः गुणसंगादुपादत्ते क्वचित् कश्चिज्जहाति च आत्मनः पितृपुत्राभ्या मनुमेयौ भवाप्ययौ न भवाप्ययवस्तूनामभिज्ञो द्वयलक्षणः तरोर्बीजविपाकाभ्यां यो विद्वाञ्जन्मसंयमौ तरोर्विलक्षणो द्रष्टा एवं द्रष्टा तनोः पृथक् प्रकृतेरेवमात्मानमविविच्या बुधः पुमान् तत्त्वेन स्पर्शसम्मूढः संसारं प्रतिपद्यते सत्त्वसंगादृशीन् देवान् रजसासुरमानुषान् तमसा भूततिर्यक्त्वं भ्रामितो याति कर्मभिः नृत्यतो गायतः पश्यन् यथैवानुकरोति तान् एवं बुद्धिगुणान् पश्यन् ननीहोऽप्यनुकार्यते यथाम्भसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमतीव भूः यथा मनोरथधियो विषयानुभवो मृषा स्वप्नदृष्टाश्च दासार्ह तथा संसार आत्मनः अर्थेह विद्यमानेऽपि संस्थितिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा तस्मादुद्धवमा भुङ्क्ष्व विषयानसदिन्द्रियैः आत्माग्रहणनिर्भातं पश्य वैकल्पिकं भ्रमं क्षिप्तोऽवमानितो सद्भिः प्रलब्धो सूयितोऽथवा ताडितः सन्निबद्धो वा वृत्त्या वा परिहापितः निष्ठितो मूत्रितो वाग्यैर्बहुधैवं प्रकम्पितः श्रेयस्कामः किच्छ्रगत आत्मनात्मानमुद्धरेत् उद्धव उवाच यथैव मनुबुद्ध्येयं वदनो वदतां वर सुदुः सहमिमं मन्ये आत्मन्यसदतिक्रमां विदुषामपि विश्वात्मन् प्रकृतिर्हि बलीयसि ऋते त्वद्धर्मनिरतान् शान्तांस्ते चरणालयान् ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामेकादशस्कन्धे द्वाविंशोऽध्यायः श्रीकृष्णार्पणमस्तु।